यथा विष्णुरुगायो विचक्रमे महीन्दिवं पृथिवीमन्तरिक्षं त्वच्छ्रोणैति श्रव इच्छमानाः पुण्यग्श्लोकं यजमानाय कृण्वति स्योना पृथिविभवानुक्षरा निवेशने यच्छानः शर्म सप्रधाः अदितिर्देवा गन्धर्वा मनुष्याः पितरोऽसुरास्तेषां सर्वभूतानां माता मेदिनी महतामही सावित्री गायत्री जगद्गुर्वे पृथ्वी बहुला विश्वा भूता कतमा काया सा सत्येत्यमृतेति वसिष्ठा इक्षुशाली यवशस्य फलाढ्ये पारिजाततरुशोभितमूले स्वर्णरत्नमणिमण्डपमध्ये चिन्तयेत् सकललोकधरित्रीं श्यामां विचित्रां नवरत्नभूषितां चतुर्भुजां तुङ्गपयोधरान्विताम् इन्दीवराक्षिं नवशालिमञ्जरीं सुगन्धदानां शरणं भजामहे सत्त्वमिवदित उना पुनन्तो यत्र धीरा मनसा वाचमक्रत अत्र सखा यः सख्यानि जानते भद्रेषां लक्ष्मीर्निहितादिवाची ओं शतञ्जीव शरदा वर्तमानित्यपनिगमो भवति शतमिति शतं दीर्घमायुः मरुतये